अध्याय 1 अर्जुन विषाद योग। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाच एव किं कुर्वत संजय। संजय उवाच दृष्टा तु पाण्डवानीकं व्यूढं दुर्योधन तदा आचार्यम् उपसंगम्य राजा वचनम् अब्रवीत्। पश्येतां पाण्डुपुत्राणाम् आचार्य महती च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। अत्र शूरा महेश्वासा भीमा अर्जुन समायुधे युयुधानो विराट च द्रुपद च महारथ दृष्टकेतु च चेकितानः काशीराज च वीर्यवान् पुरुजित कुन्तिभोज च शैब्य च नरपुङ्गवः युधामन्यु च विक्रान्त उत्तमौजा च वीर्यवान् सौभद्रो द्रौपदेया च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तमं नायका मम सैन्यस्य सज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्म च कर्ण च कृपः च समिति संजय अश्वत्थामा विकर्ण च सौमदत्ति तथा एव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्मभिरक्षितं पर्याप्तं तु इदम् एतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागम् अवस्थिताः भीष्म एव अभिरक्षन्तु भवन्तः सर्व एव हि। तस्य संजनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद उच्चैः शङ्खं दद्मो प्रतापवान्। ततः शङ्खा च भैर्यः च पनवानकगोमुखः सहसा एव अभ्यहन्यन्त सः शब्दः तुमुलः अभवत्। ततः श्वेते हये युक्ते महती स्यन्दने स्थितो माधवः पाण्डवः स एव दिव्यो शङ्खो प्रदद्मतु। पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रः युधिष्ठिरः नकुलः सहदेव च सुघोषमणिपुष्पकौ काश्यः च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नः विराटः च सात्यकी च अपराजितः द्रुपदो द्रौपदेयः च सर्वशः पृथ्वीपते सौभद्रः च महाबाहु शङ्खानः दद्मुः पृथक् पृथक्। सघोषो धृतराष्ट्राणां हृदयानि व्यदारयत नभः च पृथ्वीं च एव तुमुलः व्यनुनादयन्। अथ व्यवस्थितान् दृष्टा धृतराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनु उद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यं
इदम् आह महीपते। सेनयो उभयो मध्ये रथं स्थापय मे अच्युत। यावत् एतान् निरीक्षे अहं योद्धुकामान् अवस्थितान्। कैमयाः सह योद्धव्यम् अस्मिन् रणसमुद्यमे। योत्समानान् अवेक्षे अहं य एते अत्र समागताः। धृतराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्ता ऋषिकेशो गुडाकेशेन भारत। सेनयो उभयो मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वेषां समहीक्षिताम्। उवाच पार्थ पश्येतान् समवेतान् कुरून् इति। तत्र अपश्यत स्थितान् पार्थः पितॄन् अथ पितामहान्। आचार्यान् मातृलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा। श्वशुरान् सूरदः च एव सेनयोः उभयोः अपि। तान् समीक्ष्य सः कौन्तेय सर्वान् बन्धून् अवस्थितान्। अर्जुन उवाच कृपया परया आविष्टः विषीदन् इदम् अब्रवीत्। दृष्टा इमं स्वजनं कृष्ण युयुत्सं समुपस्थितम्। सीदन्ति मम गात्राणि मुखं च परिशुष्यति। वेपतु च शरीरी मे रोमहर्षः च जायते। गाण्डीवं स्त्रंसते हस्तात् त्वक् च एव परिदह्यते। न च शक्नोमि अवस्थातुं भ्रमति इव च मे मनः। निमित्तानि च पश्यामि विपरीतानि केशव। न च श्रेयः अनुपश्यामि हत्वा स्वजनम् आहवे। न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च। किं नः राज्येन गोविन्द किं भोगे जीवितेन वा। येषाम् अर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च। ते इमे अवस्थिताः युद्धे प्राणान् त्यक्त्वा धनानि च। आचार्याः पितरः पुत्राः तथा एव च पितामहः। मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनः तथा। एतान् न हन्तुम् इच्छामि ज्ञतः अपि मधुसूदन। अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते। निहत्य धृतराष्ट्रान् नः का प्रीति स्यात् जनार्दन। पापम् एव आश्रयेत अस्मान् हत्वा एतान् आततायिनः। तस्मात् न अर्हाः वयं हन्तु धृतराष्ट्रान् स्वबान्धवान्। स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। यद्यपि एतेन पश्यन्ति लोभोपहत चेतसः। कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। कथं न ज्ञेयम् अस्माभिः पापात् अस्मात् निवर्तितुम्।
कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दन। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः। धर्मे नष्टे कुलं कृत्स्नम् अधर्मः अभिभवति उत। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः। स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। संकरः नरकाय एव कुलघ्नानां कुलस्य च। पतन्ति पितरः हि येषां लुप्तपिण्डोदकक्रियाः। दोषे एतेः कुलघ्नानां वर्णसङ्करकारकैः। उत्स्यादन्ते जातिधर्माः कुलधर्माः च शाश्वताः। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन। नरके अनियतं वासः भवति इति अनुशुश्रुम्। अहो बत महत्पापं कर्तुं व्यवसिताः वयं। यत राज्यसुखलोभेन हन्तुः स्वजनम् उद्यताः। यदि माम अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धृतराष्ट्राः रणे हन्युः तत मे क्षेमतरं भवेत्। संजय उवाच एवम् उक्त्वा अर्जुनः सङ्ख्ये रथोपस्थे उपविशत। विसृज्य सशरं चापं शोकसंविघ्नमानसः।